भज गोविंदम भज गोविंदम गोविंदम भज मूढ़मते भज गोविंदम भज गोविंदम गोविंदम भज मूढ़मते संप्राप्ते सन्निहिते काले संप्राप्ते सन्निहिते काले नहीं नहीं रक्षति दुक्रंकरणे नहीं नहीं रक्षति दुक्रंकरणे मूढ़जहि धनागमतृष्णा कुरु सद्बुद्धिं मनसि वितृष्णा मूढ़जहि धनागमतृष्णा कुरु सद्बुद्धिं मनसि वितृष्णा यल्लभसे निज कर्मोपात्तं यल्लभसे निज कर्मोपात्तं वित्तं तेन विनोदय चित्तं वित्तं तेन विनोदय चित्तं नारी स्तन भर नाभिदेशं दृष्ट्वा मागा मोहावेशं नारी स्तन भर नाभिदेशं दृष्ट्वा मागा मोहावेशं एतन्मां सवसादिविकारं एतन्मां सवसादिविकारं मनसि विचिन्तय वारं वारं मनसि विचिन्तय वारं वारं नलिनी दलगत जलमति तरलं तद्वज्जीवितं अतिशय चपलं नलिनी दलगत जलमति तरलं तद्वज्जीवितं अतिशय चपलं विद्धि व्याध्यभिमानग्रस्तं विद्धि व्याध्यभिमानग्रस्तं लोकं शोकहतं च समस्तं लोकं शोकहतं च समस्तं यावद्वित् तोपार्जन सक्तः तावन्निज परिवारो रक्तः यावद्वित्तोपार्जन सक्तः तावन्निज परिवारो रक्तः पश्चाज्जीवति जर्जर देहे पश्चाज्जीवति जर्जर देहे वार्तां कोऽपि न पृच्छति गेहे वार्तां कोऽपि न पृच्छति गेहे यावत् पवनो निवसति देहे तावत् पृच्छति
कुशलं गेहे यावत् पवनु निवसति देहे तावत् पृच्छति कुशलं गेहे गतवति वायौ देहापाये गतवति वायौ देहापाये भार्या बेभ्यति तस्मिन् काये भार्या बेभ्यति तस्मिन् काये बालस्तावत् क्रीडासक्तः तरुणस्तावत् तरुणीसक्तः बालस्तावत् क्रीडासक्तः तरुणस्तावत् तरुणीसक्तः वृद्धस्तावत् चिन्तासक्तः वृद्धस्तावत् चिन्तासक्तः परमे ब्रह्मणि कोऽपि न रक्तः परमे ब्रह्मणि कोऽपि न रक्तः काते कान्ता कस्ते पुत्रः संसारोऽयमतीव विचित्रः काते कान्ता कस्ते पुत्रः संसारोऽयमतीव विचित्रः कस्य त्वं कः कुतः आयातः कस्य त्वं कः कुतः आयातः तत्त्वं चिन्तय तदिह भ्रातः तत्त्वं चिन्तय तदिह भ्रातः सत्सङ्गत्वे निस्सङ्गत्वं निस्सङ्गत्वे निर्मोहत्वं सत्सङ्गत्वे निस्सङ्गत्वं निस्सङ्गत्वे निर्मोहत्वं निर्मोहत्वे निश्चलतत्त्वं निर्मोहत्वे निश्चलतत्त्वं निश्चलतत्त्वे जीवन्मुक्तिः निश्चलतत्त्वे जीवन्मुक्तिः वयसि गते कः कामविकारः शुष्के नीरे कः कासारः वयसि गते कः कामविकारः शुष्के नीरे कः कासारः क्षीणे वित्ते कः परिवारः क्षीणे वित्ते कः परिवारः ज्ञाते तत्त्वे कः संसारः ज्ञाते तत्त्वे कः संसारः मा कुरु धनजन यौवनगर्वं हरति निमेषात् कालः सर्वं मा कुरु धनजन यौवनगर्वं
हरति निमेषात् कालसर्वं मायामयमिदं अखिलं हेत्वा मायामयमिदं अखिलं हेत्वा ब्रह्मपदं त्वं प्रविश विदित्वा ब्रह्मपदं त्वं प्रविश विदित्वा दिनयामिन्यौ सायं प्रातः शिशिरवसन्तौ पुनरायातः दिनयामिन्यौ सायं प्रातः शिशिरवसन्तौ पुनरायातः कालः क्रीडति गच्छत्यायुः कालः क्रीडति गच्छत्यायुः तदपि न मुञ्चति आशावायुः तदपि न मुञ्चति आशावायुः कान्ते कान्ता धनगतचिन्ता वातुल किं तव नास्ति नियन्ता कान्ते कान्ता धनगतचिन्ता वातुल किं तव नास्ति नियन्ता त्रिजगति सज्जन संगतिरेका त्रिजगति सज्जन संगतिरेका भवति भवार्णव तरणे नौका भवति भवार्णव तरणे नौका द्वादशमञ्जरिकाभिरशेषः कथितो वैयाकरणस्यैषः उपदेशो भूत् विद्यानिपुणैः श्रीमच्छङ्कर भगवच्चरणैः जटिलो मुण्डी लुञ्छितकेशः काषायाम्बर बहुकृतवेषः जटिलो मुण्डी लुञ्छितकेशः काषायाम्बर बहुकृतवेषः पश्यन्नपि च न पश्यति मूढः पश्यन्नपि च न पश्यति मूढः उदरनिमित्तं बहुकृतवेषः उदरनिमित्तं बहुकृतवेषः अङ्गं गलितं पलितं मुण्डं दशनविहीनं जातं तुण्डम् अङ्गं गलितं पलितं मुण्डं दशनविहीनं जातं तुण्डम् वृद्धो याति गृहीत्वा दण्डं वृद्धो याति गृहीत्वा दण्डं तदपि न मुञ्चति आशापिण्डं तदपि न मुञ्चति आशापिण्डम्
अग्रे वह्निः पृष्ठे भानुः रात्रौ चुबुकसमर्पितजानुः अग्रे वह्निः पृष्ठे भानुः रात्रौ चुबुकसमर्पितजानुः करतलभेक्षः तरुतलवासः करतलभेक्षः तरुतलवासः तदपि न मुञ्चति आशापाशः तदपि न मुञ्चति आशापाशः कुरुते गङ्गा सागरगमनं व्रतपरिपालनम् अथवा दानम् कुरुते गङ्गा सागरगमनं व्रतपरिपालनम् अथवा दानम् ज्ञानविहीनः सर्वमतेन ज्ञानविहीनः सर्वमतेन मुक्तिं न भजति जन्मशतेन मुक्तिं न भजति जन्मशतेन सुरमन्दिरतरु मूलनिवासः शय्याभूतलम् अजिनं वासः सुरमन्दिरतरुमूलनिवासः शय्याभूतलम् अजिनं वासः सर्वपरिग्रह भोगत्यागः सर्वपरिग्रह भोगत्यागः कस्य सुखं न करोति विरागः कस्य सुखं न करोति विरागः योगरतो वा भोगरतो वा संगरतो वा संगविहीनः योगरतो वा भोगरतो वा संगरतो वा संगविहीनः यस्य ब्रह्मणि रमते चेत्तं यस्य ब्रह्मणि रमते चेत्तं नन्दति नन्दति नन्दत्येव नन्दति नन्दति नन्दत्येव भगवद्गीता किञ्चिदधीता गङ्गाजललव कणिकापीता भगवद्गीता किञ्चिदधीता गङ्गाजललव कणिकापीता सकृदपि येन मुरारिसमर्चा सकृदपि येन मुरारिसमर्चा क्रियते तस्य यमेन न चर्चा क्रियते तस्य यमेन न चर्चा पुनरपि जननं पुनरपि मरणं
पुनरपि जननी जठरे शयनं पुनरपि जननं पुनरपि मरणं पुनरपि जननी जठरे शयनं इह संसारे बहु दुस्तारे इह संसारे बहु दुस्तारे कृपया पारे पाहि मुरारे कृपया पारे पाहि मुरारे रथ्या चर्पट विरचित कंठः पुण्या पुण्य विवर्जित पंथः रथ्या चर्पट विरचित कंठः पुण्या पुण्य विवर्जित पंथः योगी योग नियोजित चित्तः योगी योग नियोजित चित्तः रमते बालोन्मत्तवदेव रमते बालोन्मत्तवदेव कस्त्वं कोहं कुत आयातः कामे जननी को मे तातः कस्त्वं कोहं कुत आयातः कामे जननी को मे तातः इति परिभावय सर्वमसारं इति परिभावय सर्वमसारं विश्वं त्यक्त्वा स्वप्नविचारं विश्वं त्यक्त्वा स्वप्नविचारं त्वयि मयि चान्यत्रैको विष्णुः व्यर्थं कूप्यसि मय्यसहिष्णुः त्वयि मयि चान्यत्रैको विष्णुः व्यर्थं कूप्यसि मय्यसहिष्णुः भव समचित्तः सर्वत्र त्वं भव समचित्तः सर्वत्र त्वं वाञ्छस्य चिरात् यदि विष्णुत्वं वाञ्छस्य चिरात् यदि विष्णुत्वं शत्रौ मित्रे पुत्रे बन्धौ मा कुरु यत्नं विग्रहसन्धौ शत्रौ मित्रे पुत्रे बन्धौ मा कुरु यत्नं विग्रहसन्धौ सर्वस्मिन्नपि पश्यात्मानं सर्वस्मिन्नपि पश्यात्मानं सर्वत्रोत्सृज भेदाज्ञानं सर्वत्रोत्सृज भेदाज्ञानं कामं क्रोधं लोभं मोहं त्यक्त्वात्मानं भावय
कोहम् कामं क्रोधं लोभं मोहं त्यक्त्वात्मानं भावय कोहम् आत्मज्ञान विहीना मूढा आत्मज्ञान विहीना मूढा ते पच्यन्ते नरक निगूढा ते पच्यन्ते नरक निगूढा गेयं गीता नाम सहस्रं ध्येयं श्रीपति रूपमजस्रं गेयं गीता नाम सहस्रं ध्येयं श्रीपति रूपमजस्रं नेयं सज्जन संगे चित्तं नेयं सज्जन संगे चित्तं देयं दीनजनाय च वेत्तं देयं दीनजनाय च वेत्तं सुखतः क्रियते रामाभोगः पश्चाद्हन्तशरीरे रोगः सुखतः क्रियते रामाभोगः पश्चाद्हन्तशरीरे रोगः यद्यपि लोके मरणं शरणं यद्यपि लोके मरणं शरणं तदपि न मुञ्चति पापाचरणं तदपि न मुञ्चति पापाचरणं अर्थमनार्थं भावय नित्यं नास्ति ततः सुखलेश सत्यम् अर्थमनार्थं भावय नित्यं नास्ति ततः सुखलेश सत्यम् पुत्रादपि धन भाजां भीतिः पुत्रादपि धन भाजां भीतिः सर्वत्रैषा विहिता रीतिः सर्वत्रैषा विहिता रीतिः प्राणायामं प्रत्याहारं नित्यानित्यविवेकविचारं प्राणायामं प्रत्याहारं नित्यानित्यविवेकविचारं जाप्यसमेत समाधिविधानं जाप्यसमेत समाधिविधानं कुर्ववधानं महदवधानं कुर्ववधानं महदवधानं गुरुचरणाम्बुज निर्भरभक्तः
संसारादचिराद् भवमुक्तः गुरुचरणाम्बुज निर्भरभक्तः संसारादचिराद् भवमुक्तः सेन्द्रियमानस नियमादेवं सेन्द्रियमानस नियमादेवं द्रक्ष्यसि निजहृदयस्थं देवं द्रक्ष्यसि निजहृदयस्थं देवं मूढः कश्चन वैयाकरणो दुक्कृङ्करणाध्ययनधुरीणः श्रीमत्शङ्कर भगवत्शिष्यैः बोधित आसीत् शोधितकरणः भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते नामस्मरणाद् अन्यमुपायं नामस्मरणाद् अन्यमुपायं नहि पश्यामो भवाब्धितरणे नहि पश्यामो भवाब्धितरणे।